हर हर महादेव। दर्शक बंधुओं, आज हम आपको तीन लोक के देवता शिव भगवान का एक ऐसा चमत्कारी मंत्र सुनाने जा रहे हैं जिसे सुनने मात्र से जीवन की व सात पुश्तों की गरीबी स्वयं मिट जाए। जी हाँ प्रिय भक्तजनों, घर से कलह क्लेश लड़ाई झगड़ा इस मंत्र के प्रभाव से हमेशा के लिए नष्ट हो जाता है और परिवार में सुख समृद्धि शांति बनी रहती है। मान्यता है महादेव का यह बेहद ही लाभदायक मंत्र जो मनुष्य स्मरण करता है उसको अपने जीवन में अपनी इच्छा अनुसार फल प्राप्त होता है तथा उसके कारोबार व्यवसाय में वृद्धि होती है। यदि आपका कोई कारोबार है जो सही से चलता नहीं है उसमें भी आपको खूब वृद्धि मिलेगी और लाभ प्राप्त होगा तथा महादेव का आशीर्वाद सदैव आपके ऊपर बना रहेगा। साथ ही साथ आपकी संतान पर कभी कोई कष्ट नहीं आएगा। आपकी संतान जीवन भर खुश रहेगी, वह अपने जीवन में खूब तरक्की करेगी और माता लक्ष्मी सदैव आपके घर में स्थायी रूप से वास करेगी। घर में कभी पैसों की किल्लत नहीं होती। भक्तों, ध्यानपूर्वक नियमित रूप से प्रतिदिन इस मंत्र का स्मरण करें, आपको इसका फल जरूर प्राप्त होगा। तो चलिए आपको बताते हैं ये चमत्कारी मंत्र। लेकिन इसको बताने से पहले, हे महादेव, आज जो मेरे YouTube channel को सब्सक्राइब करें, वीडियो को दिल से लाइक करें, आप उनकी झोली खुशियों से भर देना और उनकी संतान की उम्र लंबी कर देना। तो भक्तों, मेरे YouTube channel को सब्सक्राइब करके वीडियो को एक दिल से लाइक कर दें और कमेंट में हर हर महादेव अवश्य लिखें ताकि आपकी हाजिरी शिव भगवान के चरणों में लग जाए। भक्तों, मंत्र कुछ इस। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ओम त्र्यंबकं यजामहे सुगंधि पुष्टि वर्धना उर्वारुकमे बांधनान् मृत्युमोक्ष्य मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनान् उर्वारुकमे बन्धनान् मृत्युमोक्ष्यमामृतात्। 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 ॐ। त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनान् उर्वारुकमिव बन्धनान् मृत्युमोक्ष्यमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनान् उर्वारुकमिव बन्धनान् मृत्युमोक्ष्यमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनान् उर्वारुकमिव बन्धनान् मृत्युमोक्ष्यमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनान् उर्वारुकमिव बन्धनान् मृत्युमोक्ष्यमामृतात्।